नमो नमः। भवतां सर्वेषां स्वागतं। गतवर्गे षष्टितमः सर्गः इति मन्ये। अस्मिन् सर्गे इक्ष्वाकुवंश्यस्य त्रिशङ्कुर्यज्ञवर्णनमासीत्। तन्मध्ये मुख्यदैवतानाम् अनागमनम्, अथ च क्रोधात् किं करोति विश्वामित्रः। त्रिशङ्को एष त्वां स्वर्गं शरीरं नयामि इति विश्वामित्रस्य गर्वोक्तिभाषणं भवति। पुनः उक्तरीत्या त्रिशङ्कोः स्वर्गे गमने अपि गुरुशब्दत्वात् इन्द्रकृतस्वीकाराच्च पुनः पृथिव्यां पतनं पततः तस्य विश्वामित्रं प्रति त्राहि इति वचनं। ततः क्रोधयुक्तस्य विश्वामित्रस्य अन्यथा सृष्टिविधाने दृढनिश्चयः, अत परमसम्भ्रान्तैः देवैः कृता विश्वामित्रप्रार्थना इति आश्चर्यमासीत् अस्माकं कथा सा। अनन्तरं ध्रुवसदृशं त्रिशङ्कोः सुखम् अस्तु इति विश्वामित्रस्य याचनं तथा। एवम् अग्रे इदानीम् अम्बरीषयज्ञवर्णनं भवति। इन्द्रकृतं तद् अश्वहरणं तत् कथम् इति वयम् अग्रे अद्य एकषष्टितमः सर्गः पठिष्यामः। तस्मात् पूर्वं मङ्गलश्लोकः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनं च प्रणमामि पुनः पुनः। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वदानने। सुप्रभात निशा राम पूर्वा संध्या प्रवर्तते। उत्तिष्ठोत्तिष्ठ भद्रं ते गमनायाभिरोचय। कौसल्या सुप्रजा राम पूर्वा संध्या प्रवर्तते। उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमान्निकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। अकर्दममिदं तीर्थं भरद्वाज निशामय रमणीयं प्रसन्नाम्बु सन्मनुष्यमनो यथा मा निषाद प्रतिष्ठां त्वमगम शाश्वती समाः यत्क्रौञ्चमिथुनादेकम् अवधीः काममोहितं न ते वागनृता काव्ये काचिदत्र भविष्यति कुरु राम कथां पुण्यां शोकबद्धां मनोरमां स्थास्यन्ति गिरय यावत् सरितश्च महीतले रामायण कथा तावत् लोकेषु प्रचरिष्यति रामस्य च कथा यावत् त्वत्कृता प्रचरिष्यति तावदूर्ध्वमदश्च त्वं मल्लोकेषु निवत्स्यसि सूर्यस्यापि भवेत् सूर्यो यज्ञैरग्निः प्रभोः प्रभुः श्रिया श्रीश्च भवेदग्र्या कीर्त्या कीर्ति क्षमा क्षमा दैवतं दैवतानां च भूतानां भूतसत्तमः तस्य के ह्यगुणा देवी वने वाप्यथवा पुरे। अम्बरीष यज्ञवर्णनम् अग्रे वयं पठामः। अद्य सारांशरूपेण अत्र एकवारं पश्यन्तु। अम्बरीषयज्ञवर्णनम् इन्द्रकृतं तद् अश्वहरणं च पुनः उपाध्याय अनुमत्या अश्वमार्गणे अम्बरीषगमनम्। एतस्मिन् समये ऋचीकसन्दर्शनं, ऋचीकमहर्षि सन्दर्शनं। तन्निकटे पशोः अभावे पुत्रं देहि इति कृतायाः यज्ञपशुः स्थाने पुत्रं याचते तत्र इति कृतायाः अम्बरीषप्रार्थनायाः वर्णनम्। अथ मध्यमपुत्रं
मध्यमपुत्रस्य नाम अस्ति शुनश्शेपः इति नाम अस्ति। तं मध्यमपुत्रं शुनश्शेपं गृहीत्वा निष्क्रान्तः अम्बरीषः। शुनश्शेपः पुष्करं तीर्थमासाद्य तत्रस्थं विश्वामित्रं प्रार्थितवान्। ततो विश्वामित्रस्य सम्यक् उक्त्या शुनश्शेपस्य दीर्घायुः प्राप्तिः अम्बरीषयज्ञसिद्धे रक्षणम् इति कथा वर्तते। बहु सम्यक् अस्ति तत्। इत्युक्ते त्यागविषये कथं पुनः इन्द्रियनिग्रहः कथम् इति बहु उत्तमकथा अस्ति। अत्र पठामः। 61तमः सर्गः। पश्यन्तु, प्रथमश्लोकः। विश्वामित्रो महातेजा प्रस्थितान् वीक्ष्यतान् ऋषीन् अब्रवीन् नरशार्दूल सर्वान् तान् वनवासिनः। महाविघ्नः प्रवृत्तोऽयं दक्षिणमास्थितो दिशमन्यां प्रपत्स्यामः तत्र तप्स्यामहे तपः इति वदति विश्वामित्रः। यदा त्रिशङ्कोः यज्ञं तत्सर्वं कार्यम् अभवत्, ते प्रस्थिताः किल। मुनिभिः सह विश्वामित्रः तपः आचरितुं कुत्र आगतवान्? दक्षिणां दिशां यदा ते गच्छन्तः आसन्, तदा किम् अभवत्? अत्र महाविघ्नः प्रवृत्तः इति पश्यति विश्वामित्रः। अतः किं करोति? पश्चिमायां दिशि वयं गच्छामः इति तत्र वदति विश्वामित्रः। तदेव अत्र वर्तते। विश्वामित्रो महातेजाः प्रस्थितान् वीक्ष्य तान् ऋषीन् सर्वान् वदति। अब्रवीत् नरशार्दूल सर्वान् तान् वनवासिनः, वने निवसन्ति ते मुनयः, तान् सर्वान् ऋषयः। महाविघ्नः प्रवृत्तः अयं दक्षिणाम् आसितोः दिशम्। अयं विघ्नः आसितः दक्षिणां दिशम् इति वदति। दिशम् अन्यां प्रपत्स्यामः इति वदति। अतः अत्र विघ्नः अस्ति कारणात् सः सम्यक् जानाति विश्वामित्रः। विघ्नः कुत्र भवति, तपः कुत्र आचरणीयम् इति तस्य ज्ञानं वर्तते। अतः अन्यां दिशं प्रपत्स्यामः तत्र तप्स्यामहे तपः इति वदति। तर्हि कुत्र ते गच्छन्ति इत्युक्ते पश्चिमायां विशालायां पुष्करेषु महात्मनः सुखं तपश्चरिष्यामः। सुखं तद् हि तपोवनम्। अत्युत्तम तपोवनं तत् हि किल। तत् हि यस्मात्, हि इत्युक्ते यस्मात् कारणात् उत्तमोत्तम तपोवनं तत्, सुखमपि तपश्चरितुम् आचरितुम्। एवमुक्त्वा महातेजाः पुष्करेषु महामुनिः, तीर्थेषु पुण्यस्थलेषु पुष्करेषु महामुनिः तप उग्रं दुराधर्षम् इत्युक्ते तत्र कोऽपि विघ्नं कर्तुं कष्टम् इति दुराधर्षं। तत्र यत्र तादृशस्थलं भवति तत्र गत्वा उग्रं तपः तपति। तेपे मूलफलाशनः, केवलं मूलानि फलानि एव अश्नाति। आहारविषयेषु अपि अतीव चिन्ता न भवति, केवलं तपसि एव मग्नः। एवम् उग्रं तपं कृतवान् सः। एतस्मिन्नेव काले कथासमये किं भवति? एतस्मिन्नेव काले तु अयोध्याधिपतिः महाराजा भवति, महान् अधिपतिः। तस्य नाम अम्बरीषः इति ख्यातः प्रसिद्धः। यष्टुं समुपचक्रमे समुपक्रमति। कः? अम्बरीषः। इत्युक्ते यष्टुं यज्ञं कर्तुम् आरभते इति अर्थः। तस्मिन्नेव काले, एतस्मिन्नेव काले यज्ञं कर्तुम् आरभते समुपचक्रमे। तस्य वै यजमानस्य, तस्य इत्युक्ते यजमानः। कः यजमानः? महाराजा अम्बरीषः,
अयोध्याधिपतिः यजमानः, तस्य यजमानस्य अम्बरीषस्य यज्ञपशुम् इन्द्रः हरति, जहारः नाम हरति इन्द्रः। प्रनष्टे पशौ, यदा पशुः नष्टः भवति, प्रनष्टः पशुः, तस्मिन् प्रनष्टे पशौ विप्रः, विप्रः इत्युक्ते पुरोहितः यज्ञं कारयति, यजमानस्य यज्ञं कारयति, विप्रः पुरोहितः राजानम् इदम् अब्रवीत्। राजानं किम् अब्रवीत्? अम्बरीषम्, अयोध्या राजानं किम् अब्रवीत्? पशुः अव्याहृतः इत्युक्ते हृतः पशुः, अभिहरति कश्चित्, न जानीमः कः पशुः अव्याहृतः राजन्, प्रनष्टः तव दुर्नयात् इत्युक्ते किमपि अधर्मकारणम्, अनीतिकारणात्, भवतः पापकारणात् वा किमपि वा, दुर्नयात् वा, अथवा अश्वस्य पालनं सम्यक् नास्ति वा, किमपि कारणात् तव दुर्नयात् राजन् प्रनष्टः। किं प्रनष्टः? पशुः अव्याहृतः, अतः एव प्रनष्टः इति वदति। यदा राजा रक्षिता भवति, पशुं रक्षिता भवति राजा, तदा यज्ञसिद्धिः भवति किल। परन्तु अरक्षितारं राजानं घ्नन्ति दोषा नरेश्वर इति वदति पुरोहितः। यत्र यत्र राजा अरक्षिता भवति अश्वस्य, यज्ञपशोः, तत्र दोषाः किं कुर्वन्ति? राज्ञः एव विनाशनं कुर्वन्ति, दोषाः, छिद्राणि। एवं सम्यक् कार्यं करणीयम्, अत्र अप्रमत्तेन कार्यं करणीयं। प्रमत्तः यत्र भवति दोषाः भवन्ति, तत्र किं भवति? यजमानस्य विनाशः भवति। एवं अरक्षितारं राजानं घ्नन्ति दोषाः नरेश्वर इति वदति। तत्र पुरोहितस्य वाक्य अतिमुख्यमस्ति। यत् यत् वदति राजा तत् तत् आचरति तस्मिन् काले भारतदेशे। प्रायश्चित्तम्, इदानीं किं कर्तव्यम् इति वदति पुरोहितः। इदानीं तु क्राइसिस्, आपत्तिः, क्लेशः, क्लिष्टकरपरिस्थितिः आगता, किं करणीयम् इति वदति पुरोहितः। प्रायश्चित्तं महत् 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 हि एतत्, महत् हि एतत्, महद्येतत्, महत् हि एतत्, महद्येतत्, नरं वा पुरुषर्षभ आनयस्व पशुं शीघ्रं यावत् कर्म प्रवर्तते। पशोः स्थले नरं वा आनयति चेत् यज्ञकार्यं समाप्तं भवति, नो चेत् तदेव पशुं शीघ्रम् आनयतु, तेन प्रायश्चित्तं तथैव भवति इदानीम् इति वदति। तत् कष्टं भवति, पशुः बलिः भवति किल, पशुः मरणं भवति यज्ञस्थले, आहुति भवति, अग्नि आहुति भवति किल। कथं नरम् आनयित्वा यज्ञपशुरिव बलिं कृत्वा नरस्य स्वर्गप्राप्तिः, अग्नि आहुति कथं भवति इति कष्टं तत्। परन्तु अत्र प्रायश्चित्तं तदेव भवति इति विप्रः वदति। एतत् कष्टमस्ति। एतत् आनयस्व पशुं वा शीघ्रं यावत् कर्म प्रवर्तते, यावत् कर्म प्रवर्तते, यज्ञकर्म यावत् मंत्र इत्यादिकं कर्म प्रवर्तते, शीघ्रमेव आनेतव्यं किल इति वदति। उपाध्याय वचः श्रुत्वा स राजा पुरुषर्षभ अन्वियेष महाबुद्धिः पशुं गोभिः सहस्रशः। पशोः अन्वेषणं करोति। पुनः सहस्रशः गोभिः इत्युक्ते गावः, इत्युक्ते धनं। तदानीं तु धनम् अस्ति किल, गावः इत्युक्ते धनमेव, धनरूपमेव तदानीं। अन्वेषणं करोति। अग्रे देशान् जनपदान् तान्
देशान् जनपदान् तान् तान् नगराणि वनानि च आश्रमाणि च पुण्यानि मार्गमाणः महीपतिः महीमतिः मार्गते अन्वेषणं करोति इति मार्गते मार्गमाणे महीपतिः स पुत्रसहितं तात सभार्यं रघुनन्दन भृगुतुङ्गे समासीनं रुचिकं संददर्शः तमुवाच महातेजा प्रणम्य अभिप्रसाद्य च महर्षिं तपसा दीप्तं रुचिक महर्षिः भवति तपसा दीप्तः सः कुत्र वर्तते भृगुपर्वते भृगुतुङ्गे पर्वतसमीपे पुत्रसहितं सभार्या कुटुम्बसहितं पुत्रैः सह भार्यया सह रघुनन्दन भृगुतुङ्गे समासीनं रुचिकं सम्पश्यति कः अम्बरीषः सम्पश्यति तमुवाच रुचिकं महर्षिं महातेजा प्रणम्य अभिप्रसाद्य नाम प्रसादं प्रसादयित्वा इत्युक्ते कुशलप्रश्नं पृष्ट्वा तस्य सम्यक् पूजां कृत्वा किमुवाच अम्बरीषः महर्षिं तपसा दीप्तं राजर्षिः अमितप्रभः राजर्षिः अमितप्रभः अपि अम्बरीषः पृष्ट्वा सर्वत्र कुशलं रुचिकं तमिदं वचः सर्वत्र कुशलमस्ति वा इति पृष्ट्वा रुचिकं तम् इदं वचः वदति किं वदति गवां शतसहस्रेण विक्रीणीषे सुतं यदि भवान् सुतं विक्रीणाति यदि भवान् विक्रीणाति अहं क्रीणामि इति अर्थः अस्ति कथं धनेन किं तत् धनं गवां शतसहस्रेण इत्युक्ते 1,00,000 गवां तेन यदि सुतं भवान् ददाति पशोरर्थे यज्ञपशुः भवति पुत्रः महाभागा कृतकृत्योऽस्मि भार्गवा इति वदति पश्यन्तु अत्र एतत् सामान्यवाक्यं नास्ति यज्ञपशुः यज्ञे आहुतिः भवति अग्नौ एवं गवां शतसहस्रेण विक्रीणीषे सुतं यदि तथा भवान् विक्रीणीषे पशोः अर्थे यज्ञार्थे महाभाग कृतकृत्योऽस्मि भार्गवा मम कार्यं समाप्तं सम्यक् भवति राज्यकार्यम् एतत् यज्ञमपि प्रजासंरक्षणकार्यमेव किल यज्ञमपि अतः कृतकृत्योऽस्मि भार्गवा सर्वे परिगता देशा यज्ञियं न लभे पशुं किमर्थम् इदानीं नरस्य आवश्यकम् इति चेत् सर्वे अपि देशाः विविध प्रान्तेषु सम्यक् यज्ञीयं पशुं अन्विष्यन्ते परन्तु कुत्रापि न लभन्ते इति वदति दातुमर्हसि मूल्येन सूतम् एकम् इतो मम कृपया ददातु यदि शक्यते मूल्येन किं तत् मूल्यम् इत्युक्ते गवां शतसहस्रं तेन मूल्येन सुतमेकम् इतो मम इति वदति एवमुक्तः महातेजा ऋषिकः तु अब्रवीत् वचः एवमुक्तः ऋषिकः महातेजाः इदम् अब्रवीत् किं वचः नाहं ज्येष्ठं नरश्रेष्ठ विक्रीणीयां कथञ्चन ज्येष्ठः पुत्रः न विक्रीयते दातुं न शक्यते इति वदति ज्येष्ठपुत्रः नाहं ज्येष्ठं नरश्रेष्ठ विक्रीणीयां कथञ्चन ऋचिकस्य वचः श्रुत्वा तेषां माता इत्युक्ते त्रयाणां पुत्राणां माता महात्मनां त्रयाणां पुत्राणां महात्मनां माता किं वदति उवाच नरशार्दूलम् अम्बरीषम् इदं वचः
अविक्रेयं सुतं ज्येष्ठं भगवान् आह भार्गवः। भार्गवः नाम रुचिकः महर्षिः किं वदति? अविक्रेयं ज्येष्ठं सुतम् इति वदति। भगवान् आह भार्गवः ममापि प्रियं दयितं विद्धि। विद्धि नाम जानीहि, जानातु। कनिष्ठं, कनिष्ठपुत्रस्य नाम शुनकः इति। कनिष्ठं शुनकं प्रभो तस्मात् कनीयसं कनीयसं पुत्रं न दास्ये तव पार्थिवा। कनिष्ठः अपि मम अत्यन्तं प्रियम्, अतः तस्मात् कनीयसं पुत्रं न दास्ये तव पार्थिवा इति वदति। पिता वदति, माता वदति किल। प्रायेण हि, माता किं वदति? प्रायेण हि नरश्रेष्ठा ज्येष्ठाः पितृषु प्रियाः। वल्लभाः इत्युक्ते प्रियाः। मातॄणां च कनीयां सह तस्मात् इत्युक्ते प्रायेण बहुत्र ज्येष्ठपुत्रः पितुः प्रियः भवति। मातॄणां कनिष्ठः पुत्रः प्रियः भवति इति सामान्यतया लोके व्यवहारः अस्ति। अतः प्रायेण हि नरश्रेष्ठा ज्येष्ठाः पितृषु वल्लभाः मातॄणां च कनीयां सह तस्मात् रक्ष्ये कनीयसं। रक्षां कर्तुमर्हामि कनिष्ठं पुत्रम् इति वदति। उक्तवाक्ये मुनौ तस्मिन् मुनिपत्न्यां तथैव च मध्यमपुत्रः अस्ति, तस्य नाम शुनशेपः। सः किं वदति? यदा मुनिः उक्तवाक्यः भवति, एवम् उक्तवाक्ये मुनौ तस्मिन् मुनिपत्न्यां तथैव च पितरि मातरि शुनशेपः स्वयं राम, हे राम। इदानीं कथा भवति किल अत्र। शतानन्दः कथां वदति किल रामं, तदेव शुनशेपः स्वयं राम मध्यमः वाक्यम् अब्रवीत्। मध्यमपुत्रः शुनशेपः किं वाक्यम् अब्रवीत्? स्वयं पिता ज्येष्ठम् अविक्रीयम् इति वदति किल। पिता ज्येष्ठम् अविक्रेयम् माता च आह कनीयसम् विक्रेयं मध्यमं मन्ये। अहं मन्ये इदानीं मध्यमं विक्रेयं सोल्ड् इति मन्ये इति वदति। अतः राजपुत्र नयस्व माम् इति वदति। त्यागं पश्यतु अत्र। हे अम्बरीष राजपुत्र नयस्व माम् इति वदति। दुःखमेव भवति परन्तु तथापि नयस्व माम् इति वदति। अथ राजा महाबाहो वाक्यान्ते ब्रह्मवादिनः हिरण्यस्य सुवर्णस्य कोटिभिः रत्नराशिभिः गवां शतसहस्रेण शुनशेपं नरेश्वरः गृहीत्वा परमप्रीतः जगाम रघुनन्दन। अत्र बहुधनं हिरण्यस्य सुवर्णस्य कोटिभिः रत्नराशिभिः अपि दत्वा गवामपि शतसहस्रेण दत्वा शुनशेपं नरेश्वरः गृहीत्वा। अत्र पश्यन्तु, शुनशेपस्य अपि दुःखं, मातापितॄणामपि दुःखं, परन्तु कार्यम्। अतः तत्र दुःखम् अत्र सुखं। महाराजस्य तु अतः एव परमप्रीतः, इत्युक्ते कार्यसिद्धिः भवति इति तस्य कार्यम् इति जगाम रघुनन्दन, हे राम गच्छति। अम्बरीषः राजर्षि रथमारोप्य शुनशेपं तं मध्यमपुत्रं रथमारोप्य सत्वरः महातेजा जगाम आशु। आशु नाम शीघ्रं। महायशाः महाप्रसिद्ध राजा गच्छति इति 61तमः सर्गः। इदानीं 62तमः सर्गः। शुनशेपं नरश्रेष्ठः। हे नरश्रेष्ठ राम, शुनशेपं गृहीत्वा तु महायशाः व्यश्रमत्
व्यश्रमत् नाम विश्राम्यति। किञ्चित् विश्रामं करोति। कुत्र? पुष्करे, तीर्थे, मार्गमध्ये, मध्याह्ने, मध्याह्ने मार्गमध्ये किञ्चित् विश्रामं करोति राजा अम्बरीषः। रघुनन्दन तस्य विश्रममाणस्य, यदा सः विश्रमते अम्बरीषः, तस्य विश्रममाणस्य शुनशेपः महायशाः पुष्करं ज्येष्ठम् आगम्य विश्वामित्रं ददर्शः। तत्र आगत्य विश्वामित्रं पश्यति। तप्यन्तं ऋषिं, तप्यन्तं ऋषिभिः, ऋषिभिः सह सः तपः करोति। एकक्षणम्। अत्र पुष्करं क्षेत्रम् इति अन्यत् भवति। अत्र किमर्थं ज्येष्ठम् अस्ति इति अहं नावगच्छामि। पुष्करं क्षेत्रम् इति अस्ति अन्येषु पुस्तकेषु। अस्तु, चिन्ता नास्ति। पुष्करम् आगम्य विश्वामित्रं ददर्शः। कः? शुनशेपः। यदा राजा किञ्चित् विश्रामं स्वीकरोति तदा पुष्करे विश्वामित्रं पश्यति। कः? शुनशेपः। ददर्शः तप्यन्तं ऋषिभिः सार्धं मातुलं परमातुरः। एषः शुनशेपस्य मातुलः अस्ति विश्वामित्रः। तप्यन्तं ऋषिभिः सार्धं मातुलं परमातुरः। परमातुरः, किमर्थं परमातुरः शुनशेपः इत्युक्ते दुःखेन आतुरः। अतीव दुःखं किल, इदानीं जीवित समापनं किल यज्ञसमये इति विषण्णवदनः। विषण्णवदनः दुःखमुखं, तथा विषण्णवदनः दीनः भवति सः। तृष्णया, तृष्णया इत्युक्ते पिपासया, श्रमेण च, श्रमेण च किं भवति? वदनं कथं भवति? विषण्णवदनं भवति किल, मुखं सर्वं विषादम् आप्नोति किल मुखं। पपात अंके, अंके मुनेः राम वाक्यं च इदम् उवाचः। विश्वामित्रस्य अंके पतति इत्युक्ते प्रियं यत् प्रिय बालकः किं करोति? अंके पतति किल। यदा उपविशति तदा अंके पतति। पतित्वा इदं वाक्यम् उवाच। किं वदति शुनशेपः विश्वामित्रं? न मे अस्ति माता न पिता न ज्ञातयः बान्धवाः। कुतः बान्धवाः? मम पिता एव नास्ति, मम माता एव नास्ति, कुतः बान्धवाः? कः मम रक्षां करोति इति पतित्वा अतीव मनः अपि हृदयमपि चलति किल तत् वाक्यं श्रुत्वा। न मे अस्ति माता न पिता, मम रक्षिता कः इदानीम् इति चिन्तनं। कुतः बान्धवाः इति वदति। अतः त्रातुमर्हसि, भवान् मां रक्षतु इति। त्रातुमर्हसि इत्युक्ते भवान् मां रक्षितुमर्हसि इति अर्थः। इत्युक्ते भवान् मां रक्षतु इति अर्थः। त्रातुमर्हसि मां सौम्य, हे सौम्य, प्रिय संबोधनं। हे सौम्य, धर्मेण मुनिपुंगव, धर्मेण मां रक्षतु। अहं न जानामि कथं मम त्राणं, मम रक्षणं कथम् इति अहं न जानामि। त्राता त्वं हि, यस्मात् त्वमेव रक्षिता, त्वमेव त्राता। हे नरश्रेष्ठ, सर्वेषामपि त्वं हि भावनः, सर्वेषामपि भावनः, रक्षिता अपि त्वमेव। राजा च कृतकार्यः। क्षणम्।
राजा च कृतकार्यः स्यात् अहं दीर्घायुरव्ययः। भवान् कथं रक्षतु इत्युक्ते यथा राजा कृतकार्यः भवति, अम्बरीषस्यापि कार्यं समापनं यथा भवति स्यात्, यथा स्यात् तथा करोतु कृपया। अहमपि यथा दीर्घायुः अव्ययः, दीर्घायुः यथा अहमपि भवामि, अव्ययः इत्युक्ते क्षीणं न भवति मम शरीरम् इति, यथा न भवति तथा करोतु। इदानीं राजकार्यं सम्यक् भवति इत्युक्ते तस्य आयुः समापनं किल। यज्ञपशु इत्युक्ते आयुसमापनं किल, तत्र अग्नौ समर्पणं भवति। अतः उभयमपि भवान् करोतु। कथं करोति भवान् इति अहं न जानामि, अहं कृपया भवान् एव अत्र सहायं करोतु इति शरणागतं विश्वामित्रं शरणं एवं प्रार्थयति। स्वर्गलोकमुपाश्नीयां तपस्तत्त्वा ह्यनुत्तमम्। अहं कथमपि स्वर्गलोकं सम्यक् तपः कृत्वा यथा प्राप्नुयां तथा कृपया करोतु इति प्रार्थनां करोति। स्वर्गलोकमुपाश्नीयां तपस्तप्त्वा हि अनुत्तमम् समे नातः हि अनाथस्य भव्येन चेतसा। सः भवान् मम नाथः भवतु, इत्युक्ते मम नाथः भवतु। किमर्थम्? अहम् इदानीम् अनाथः अस्मि। हि अनाथस्य, यस्मात् कारणात् इदानीं मम रक्षिता नास्ति, अनाथः अस्मि। कथं मम रक्षणम् इत्यपि अहं न जानामि। दुःखेन परितप्तः अस्मि, आतुरः अस्मि। भवान् मम नाथः भवतु। त्वं मम नाथा भव भव्येन चेतसा, इत्युक्ते मङ्गलयुक्तेन चित्तेन, मङ्गलयुक्तेन चेतसा इत्युक्ते मनसा, शुद्धचित्तेन इति अर्थः। कथं मम रक्षां करोतु इत्युक्ते त्रातुमर्हसि। कथं मम रक्षितुमर्हसि भवान् इत्युक्ते यथा पिता इव पुत्रं, यथा पिता पुत्रं रक्षयति धर्मात्, धर्मात् धर्मात् धर्मात्मन् इति वदति। हे धर्मात्मन्, हे धर्मात्मन्, हे विश्वामित्र, धर्मात्मन् त्रातुमर्हसि अस्मात् किल्बिषात्, अस्मात् कष्टात्, पापात्। तस्य तद्वचनं श्रुत्वा विश्वामित्रः महातपाः सान्त्वयित्वा बहुविधं, सान्त्ववचनं वदति। भवान् रोदनं तथा मा करोतु, दुःखातुरः मा भवतु इति सान्त्ववचनम् उक्त्वा बहुविधं पुत्रान् इदम् उवाचः। सर्वान् पुत्रान् एवं वदति। किं वदति? यत्तु कृते पितरः पुत्रान् जनयन्ति शुभार्तिनः। यत्तु कृते पितरः पुत्रान् जनयन्ति शुभार्तिनः परलोकहितार्थाय तस्य कालोऽयमागतः इति वदति। इदानीं परलोकहितार्थं यत् भवति तस्य कालः आगतः इति वदति। इत्युक्ते यदा पुत्राः, पिता जनयति पुत्रान् सर्वान्, तदा परलोककार्यार्थं पिता यदा चिन्तयति तदा पुत्राः सर्वेपि कुर्वन्ति। तदेव अद्य पृच्छति, हे पुत्राः, भवन्तः एतत् कार्यं करोतु इति वदति। तस्मात् पूर्वम् इदानीं सः कालः आगतः इति वदति। अयं कालः आगतः, कालोऽयम् आगतः परलोकहितार्थाय किं कुर्वन्तु भवन्तः इति अग्रे वदति। तत् बहु आश्चर्यं भवति। तत् पुत्राः सर्वेपि विस्मयं प्राप्नुवन्ति। अयं मुनिसुतः बालः मत्तः शरणमिच्छति किल। अयं मुनिसुतः बालः मत्तः शरणमिच्छति। अस्य जीवितमात्रेण प्रियं कुरुत पुत्रकाः। भवन्तः किं कुर्वन्तु, अस्य जीवितं यथा संरक्षणं भवति, जीवितमात्रेण प्रियं, जीवितमात्रेण इत्युक्ते यथा जीवितं भवति
तथा प्रियं कुर्वन्तु पुत्रकाः इति वदति विश्वामित्रः। इत्युक्ते अत्र पश्यन्तु आश्चर्यमस्ति। अत्र सर्वे सुकृतकर्माणः, भवन्तः सर्वे अपि धर्मपरायणाः, मम पुत्राः, विश्वामित्रस्य पुत्राः, पशुभूताः नरेन्द्रस्य तृप्तिम् अग्नेः प्रयच्छत। भवन्तः सर्वे पशुभूताः, यज्ञपशु भूत्वा भवन्तः सर्वे नरेन्द्रस्य यज्ञे अग्नेः तृप्तिं प्रयच्छत। भवन्तः सर्वे अपि अग्नौ आहुतं भूत्वा अग्नेः तृप्तिं कृत्वा नरेन्द्रस्य यज्ञं यथा समाप्तं भवति तथा कुर्वन्तु इति वदति पुत्रान्। आश्चर्यं किल तत्? इत्युक्ते इदानीं शुनशेपस्य प्राणं रक्षयित्वा स्वपुत्रत्यागं करोति विश्वामित्रस्य इति त्यागस्य उपरि त्यागमस्ति अत्र। प्रथमं शुनशेपः स्वयं, मध्यमपुत्रः स्वयं त्यागं करोति। द्वितीयत्यागमस्ति पुत्राणां विश्वामित्रस्य त्यागबुद्धिः अस्ति। परन्तु अत्र पुत्राः किञ्चित् सम्यक् न वदन्ति। अत्र अग्रे पश्यन्तु। नातवांश्च शुनशेपः। इदानीं शुनशेपः नातवान् भवतु, तस्य अनाथः अस्ति शुनशेपः। नातवांश्च यज्ञश्च अविघ्नतः भवेत्। अत्र उभयं कार्यं भवति। यज्ञसमाप्तिः सर्वं सम्यक् भवति यदा भवन्तः सर्वे गत्वा यज्ञपशु भवन्ति चेत्, यज्ञपशु भूत्वा पुनः शुनशेपः अपि नातवांश्च भवति, तस्यापि रक्षणं भवति, नाथः भवति। एवम् उभयकार्यं वयं कुर्मः इति वदति विश्वामित्रः। देवताः तर्पिताश्च स्युः। तत्र किं भवति? देवताः अपि तर्पिताः भवन्ति यज्ञसमये। मम चापि कृतं वचः। मम अपि वचः कृतकृत्यं भवति किल, एवं भवन्तः कुर्वन्तु इति विश्वामित्रः वदति। मुनेः तत् वचनं श्रुत्वा मधुच्छन्दादयः सुताः, मधुच्छन्दादयः, एकक्षणं, मधुच्छन्दादयः इत्युक्ते तत्र पुत्रस्य नाम, प्रथमपुत्रस्य नाम अस्ति मधुच्छन्दः इति नाम अस्ति। आदयः इत्युक्ते अन्ये सुताः सर्वे अपि। मधुच्छन्दः आदयः इत्यादयः सुताः सर्वे साभिमानम्, अहङ्कारेण अभिमानेन हे नरश्रेष्ठ सलीलम् इदम् अब्रुवन्। सलीलम् इत्युक्ते तत्र वाक्यस्य आदरणं न कुर्वन्ति। विश्वामित्रस्य वाक्यस्य आदरणं न कुर्वन्ति। सलीलम् इति लीलं, लीलया एवं वदन्ति। किं वदन्ति सलीलं? कथम् आत्मसुतान् हित्वा, हित्वा इत्युक्ते त्यागं कृत्वा, कथं स्वसुतान्, स्वस्य सुतान् कथम् आत्मसुतान् हित्वा त्रायसे अन्यसुतं विभो इति वदन्ति। आत्मसुतान् त्यागं कृत्वा अन्यसुतं कथं त्रायसे भवान्? अकार्यम् एतत् न कर्तव्यम्, अकार्यम् इव पश्यामः। एतत् कथमस्ति इति चेत् श्वमांसम् इव भोजने। यथा भोजनसमये शुनकस्य मांसं खादने कथम् असमीचीनं भवति, अकार्यं भवति, भवतः अपि एतत् कार्यं तथैव दृश्यते इति अनादरणवचनं वदन्ति। सलीलम् इत्युक्ते अनादरणं कृत्वा, कथम् आत्मसुतान् हित्वा त्रायसे अन्यसुतं विभो, अकार्यमिव पश्यामः, श्वमांसम् इव भोजने। तेषां तद्वचनं श्रुत्वा, तेषां तद्वचनं श्रुत्वा पुत्राणां मुनिपुङ्गवः क्रोधसंरक्तनयनः। विश्वामित्रः कथं भवति? तस्य आदरणं नास्ति चेत् क्रोधसंरक्तनयनः
व्याहर्तुम् उपचक्रमे, व्याहर्तुम् इत्युक्ते व्याहरति इत्युक्ते वदति, वक्तुम् उपचक्रमे इति अर्थः, वक्तुम् आरभते इति अर्थः। किं वक्तुम् आरभते? निस्साध्वसमिदं। साध्वसम् इत्युक्ते अतीव भीतिः, भयङ्करं, टेरर् इति साध्वसम्। निस्साध्वसम् इत्युक्ते किमपि भयमेव नास्ति तेषां। सलीलं वदति, अनादरणं, झटिति अनादरणं कृत्वा वदति किल पितरं। निस्साध्वसम् इदं प्रोक्तं धर्मात् अपि विगर्हितं। धर्मदृष्ट्या अपि निन्दायुक्तमेतत् भवन्तः एतादृशवाक्यम् उक्तवन्तः इति क्रोधम् आगच्छति। निस्साध्वसमिदं प्रोक्तं धर्मादपि विगर्हितम् अतिक्रम्य तु मद्वाक्यम्। अत्र पश्यन्तु, एकं दोषं निस्साध्वसमिदं प्रोक्तम्, एकं दोषं। द्वितीयदोषं धर्मात् अपि विगर्हितं। रक्षणार्थं त्यागबुद्धिः आवश्यकं। तत्र यत्र त्यागः नास्ति तत्र धर्मः नास्ति। धर्मादपि विगर्हितं मत् वाक्यमपि अतिक्रमितं। दारुणं रोमहर्षणम् उक्तं। यत् दारुणं वचनम् उक्तं, रोमहर्षणम् उक्तं, अतः शापं ददाति। किं वदति? श्वमांसभोजिनः सर्वे वासिष्ठाः इव जातिषु। यथा वासिष्ठान् शापं ददाति पूर्वं, तथैव स्वपुत्रान् शुनकमांसभोजिनः पूर्णं वर्षसहस्रं पृथिव्याम् अनुवत्स्यथ इति शापं ददाति। वर्षसहस्रम्, अतिदीर्घकालं, पूर्णं वर्षसहस्रं पृथिव्यां नीचजन्म प्राप्य। इत्युक्ते श्वमांसभोजनम् इत्युक्ते अत्यन्तं नीचजन्म किल, तत्र भेदः अपि न भवति। शुचिः किम् अशुचिः किम् इति भेदः न भवति। तादृश नीचजन्म प्राप्य जीवन्तु पृथिव्याम् इति शापं ददाति। कृत्वा शापसमायुक्तान् पुत्रान् मुनिवरः तदा शुनशेपम् उवाच आर्तम् इत्युक्ते दुःखितं। शुनशेपम् उवाच रक्षां निरामयं कृत्वा, निरामयं रक्षां कृत्वा, तस्य उपदेशं करोति। यथा तस्य रक्षा भवति शुनशेपस्य। किं तत्? पवित्रपाशैः आबद्धः रक्तमाल्यानुलेपनः वैष्णवं यूपम् आसाद्य वाग्भिरग्निम् उदाहरा इति वदति। इत्युक्ते वैष्णवं यूपम् इत्युक्ते यज्ञस्थले यूपस्तम्भः भवति। यूपस्तम्भः एव वैष्णवं यूपस्तम्भः इति वदन्ति। तत्र बध्नाति पशुं, यज्ञपशुं। कथं बध्नाति? पाशैः। कीदृशैः पाशैः? मङ्गलयुक्तपाशैः, पवित्रपाशैः आबद्धः। कुत्र आबद्धः? यूपस्तम्भे आबद्धः। वैष्णवं यूपस्तम्भं। पुनः रक्तमाल्य इत्युक्ते रक्तवर्ण माला भवति किल। माला इत्युक्ते पुष्पमाला इत्यादिकं। तादृशमाल्या, रक्तवर्णमाल्यानि अनुलेपनः अपि, चन्दनलेपनम् इत्यादि भवन्ति पशोः। किमर्थम् इत्युक्ते तत्र अग्निसमर्पणं भवति। तत्र पशोः दहनं भवति, इत्युक्ते मरणं भवति तत्र। वैष्णवं यूपमासाद्य भवान् किं करोतु? यदा भवान् तत्र आबद्धः भवति तदा अग्निं वाग्भिः इत्युक्ते मन्त्रैः, वचनैः उदाहरति इत्युक्ते तत्र मन्त्रैः भवान् वदतु एतत् इति मन्त्रम् उपदेशं करोति।
एतत् वाग्भिः अग्निम् उदाहर इति वदति। इमे च गाथे द्वे, द्वे गाथे इत्युक्ते गीतद्वयं मन्त्रम् उपदेशं करोति, इत्युक्ते वाक्यद्वयमिव मन्त्रद्वयम्। इमे च गाथे द्वे दिव्ये गायेथा, गानं करोतु, मन्त्रद्वयं तत् गाथद्वयं, द्वे गाथे दिव्ये गायेथा मुनिपुत्रका, हे शुनश्वेप तथा भवान् गायतु, तेन अग्निः तृप्तिः भवति, तेन भवतः रक्षणं भवति इति वदति। सुसमाहितः इत्युक्ते समाधिचित्तेन, एकाग्रचित्तेन, भक्त्या इति अर्थः। त्वरया राजसिंहं तम् अम्बरीषमुवाचः। एकक्षणं, दिव्ये गायेथा मुनिपुत्रका अम्बरीषस्य यज्ञे अस्मिन् ततः सिद्धिमवाप्स्यसि। अम्बरीषस्य यज्ञे अस्मिन् एतत् द्वयमेतत् गायति चेत् ततः सिद्धिम् अवाप्स्यसि इति वदति। इदानीं शुनश्शेपः गृहीत्वा ते द्वे मन्त्रयुक्ते गाथे सुसमाहितः, इत्युक्ते भक्त्या एकाग्रचित्तेन, त्वरया राजसिंहम् अम्बरीषं तम् उवाचः। किं वदति अम्बरीषम् इत्युक्ते, राजसिंह महाबुद्धे शीघ्रं गच्छावहे वयम् इति वदति। निवर्तयस्व राजेन्द्र दीक्षां च समुदाहर, यज्ञदीक्षां स्वीकरोतु, शीघ्रं वयं कार्यं कुर्मः इति वदति शुनश्शेपः। तद्वाक्यं ऋषिपुत्रस्य श्रुत्वा हर्षसमन्वितः, उत्साहवाक्यं किल तत्, कार्यं शीघ्रं कुर्मः इति वदति चेत् उत्साहवाक्यं, तत् श्रुत्वा गच्छति, जगाम नृपतिः शीघ्रं, शीघ्रं गच्छति। कुत्र गच्छति? यज्ञवाटं, यज्ञस्थलम्। अतन्द्रितः, अतन्द्रितः इत्युक्ते तन्द्रा इत्युक्ते लेजिनेस्, आलस्यं, तत् किमपि नास्ति, उत्साहम्, अतन्द्रितः, शीघ्रं तादृशं कृत्वा अग्रे गच्छति राजा। सदस्यानुमते राजा पवित्रकृतलक्षणं पशुं रक्तांबरं कृत्वा यूपे तं समबन्धयत्। सदस्य अनुमते इत्युक्ते पुरोहित विप्राः सर्वे सदसि भवन्ति किल, सदस्यानुमते, तेषाम् अनुमतिं प्राप्य राजा किं करोति? पशुं रक्तांबरम् इत्युक्ते शुनश्शेपम्, एतत् मध्यमपुत्रं, ऋचिकस्य मध्यमपुत्रं यूपे समबन्धयत्। समबन्धयत् इत्युक्ते सम्बन्धयति, सम्बन्धयति इत्युक्ते तत्र बध्नाति इति अर्थः। कुत्र? यूपस्तम्भे, यूपे, तत् पूर्वमपि आसीत् किल, वैष्णवं यूपमासाद्य इति अस्ति। पवित्रकृतलक्षणं पशुं रक्तांबरम्, अम्बरम् अपि, तस्य वस्त्रमपि तथैव रक्तवर्णं भूत्वा करोति। स बद्धः, कः? शुनश्शेपः, सः बद्धः वाग्भिः, किं करोति? यदा बद्धः भवति तत्र यज्ञस्थले, वाग्भिः, अग्नि अग्र्याभिः, वाग्भिः अग्र्याभिः उत्तमवाक्यैः इति अर्थः। अग्र्याभिः इत्युक्ते उत्तमोत्तमवाक्यैः, मन्त्रैः, अभितुष्टाव इत्युक्ते अभिस्तुतिः, स्तुतिः करोति, स्तुतिं करोति। अभितुष्टाव वै सुरौ इन्द्रम् इन्द्रानुजं चैव यथा यथावतु मुनिपुत्रकः, प्रार्थनां करोति। कौतौ, कौतौ प्रार्थनां करोति, इन्द्रं प्रार्थनां करोति, इन्द्रम् उद्दिश्य प्रार्थयति। पुनः इन्द्रानुजम् इत्युक्ते उपेन्द्रम्, उपेन्द्रम् उद्दिश्य अपि प्रार्थनां करोति। इन्द्रं प्रार्थयति, उपेन्द्रं प्रार्थयति, एवं सुरौ द्वौ, इन्द्र उपेन्द्रौ प्रार्थयति। यथावतु मुनिपुत्रकः, ततः
प्रीतः सहस्राक्षः। इदानीम् इन्द्रः प्रीतः भवति। सहस्राक्षः इत्युक्ते इन्द्रः। रहसि रहस्यस्तुतिः। एतत् रहस्यस्तुतिः किल, इत्युक्ते यज्ञवाटिकायां तत्र एव स्थित्वा त्यागबुद्धिना शुद्ध आत्मना प्रार्थनां करोति। एवं रहस्यस्तुतितोषितः। तदा किं करोति इन्द्रः? दीर्घमायुः तदा प्रादात् दीर्घायुः ददाति। प्रादात् शुनशेपाय वासवः वासवः शुनशेपाय दीर्घमायुः तदा प्रददाति। स च राजा नरश्रेष्ठ यज्ञस्य च समाप्तवान्। यज्ञस्य अपि राजा समापयति। बहुगुणं फलं प्राप्नोति राजा। सहस्राक्ष प्रसादात् इन्द्रस्य प्रसादजम् इतोपि अधिकं फलं प्राप्नोति। यज्ञस्य बहुगुणं फलं प्राप्नोति इत्युक्ते अत्र यज्ञसमापनम् अभवत्, पुनः शुनशेपस्य अपि रक्षणम् अभवत्। विश्वामित्रोऽपि धर्मात्मा भूयः तेपे महातपाः पुष्करेषु नरश्रेष्ठ दशवर्षशतानि च। एवं अत्र आश्चर्यं किम् अस्ति चेत् तस्य तपोबलकारणात् विश्वामित्रः मन्त्रोपदेशेन शुनशेपस्य रक्षणं कृतवान् इति सारांशः। पुनः यदा देवाः अपि तृप्तयः भवन्ति, तादृश तपोबलकारणात् विश्वामित्रः एवं कार्यं करोति इति अत्र कथा सारांशः अस्ति। पुनः विश्वामित्रः अधिकम् अधिकं भूयः इत्युक्ते अधिकम् अधिकं तपः तेपे धर्मात्मा कुत्र पुष्करेषु नरश्रेष्ठ दशवर्षशतानि च। पुनः अपि 1,00,000 वर्षाणि एवं करोति, तपः करोति इति अर्थः। अग्रिमः सर्गः 63तमः सर्गः। पूर्णे वर्षसहस्रे तु व्रतस्नातं महामुनिम् अभ्यगच्छन् सुराः सर्वे तपः फलचिकीर्षवः। यदा सः वर्षसहस्रं व्रतस्नातं महामुनिं संपूर्णं यदा करोति, तदा सर्वे अपि सुराः इत्युक्ते देवाः अभ्यगच्छन् समीपम् आगच्छन्ति। तपः फलं भवति किल, तपः फलं दातुं कर्तुं, चिकीर्षवः इत्युक्ते कर्तुं, तपः फलं दातुं ते सर्वे देवाः आगच्छन्ति। किं वदन्ति अत्र पश्यन्तु। विश्वामित्रम् अब्रवीत् सुमहातेजा ब्रह्मा। ब्रह्मा देवैः सह आगच्छति किल, वचः वदति। किं वचं? सुरुचिरम् इत्युक्ते मधुरं वचनं वदति। किं वदति इत्युक्ते ऋषिः त्वम् असि भद्रं ते इति वदति। त्वं ऋषिः ये विश्वामित्र इति वदति। स्वार्जितैः कर्मभिः शुभैः, शुभकर्म स्व अर्जितैः, स्वेन अर्जितैः शुभैः कर्मभिः ऋषिः त्वम् इदानीम् इति वदति। ऋषिः इति वक्तुं सामान्यतया तादृश सर्टिफिकेट् ब्रह्मा यदि ऋषिः इति सर्टिफिकेट् ददाति तत् सामान्यतया न लभते। इत्युक्ते किञ्चित् पुण्यैः कार्यैः एव स्वार्जितैः एव भवति इति अर्थः अस्ति। डिग्री प्राप्तवान् इति अर्थः अस्ति। तमेव मुक्त्वा देवेशः इत्युक्ते ब्रह्मा त्रिदिवं पुनरभ्यागात्। एवं डिग्री सर्टिफिकेट् दत्वा पुनः सः स्वर्गलोकं पुनरभ्यागात् इति कथा। विश्वामित्रः महातेजा भूयस्तेपे महत्तपः। सः इतोपि अधिकं तपः तेपे तपं तप्यति, महत्तपः तपति पुनः। ततः कालेन महता बहुकालानन्तरं मेनका
परमाप्सरा पुष्करेषु नरश्रेष्ठ स्नातुं स्नानं कर्तुं समुपचक्रमे समुपक्रामति तां ददर्श पश्यति महातेजा विश्वामित्रः तां मेनकां पश्यति कुशिकात्मजः सा मेनका कथमस्ति रूपेण अप्रतिमा रूपेण अति असामान्यं समानमेव नास्ति भुवि इति अर्थः। जलदः इत्युक्ते मेघः मेघे यथा मेघस्य परितः यथा विद्युत् कान्तिः भवति रजतरूपेण कान्तिः भवति विविधवर्णे रूपेण कान्तिः भवति तदा प्रकाशः यथा भवति जलदस्य सौन्दर्यं यथा वर्धते विद्युतं जलदे यथा तथा मेनका अपि रूपेण अप्रतिमा भवति। कंदर्प दर्प वशगः कंदर्प दर्प इत्युक्ते कंदर्प इत्युक्ते कामः दर्पः इत्युक्ते मदः कामेन मदः वशं प्राप्नोति विश्वामित्रः। कंदर्प दर्प वशगः मुनिः ताम् इदम् अब्रवीत् तां मेनकाम् इदम् अब्रवीत् अप्सरः स्वागतं ते अस्तु इति वदति। वस च इह मम आश्रमे वसतु इति वदति। अनुगृणीष्व भद्रं ते मदनेन विमोहितं मदनेन इत्युक्ते कंदर्प काममोहेन मदनेन विमोहितं माम् अनुगृणीष्व भद्रं ते भवत्याः मङ्गलं भवतु इति वदति। इत्युक्ता सा वरारोहा इत्युक्ते सुन्दरी तत्र आवासम् अथ अकरोत् तत्र निवसति सा मेनका अप्सरः। तपसः हि महाविघ्नः विश्वामित्रम् उपागमत्। इदानीं विश्वामित्रस्य तपसः एवं महाविघ्नः उपागच्छति विश्वामित्रं। तस्यां वसन्त्यां वर्षाणि पञ्च च राघव इत्युक्ते कति वर्षाणि सा तत्र निवसति मेनका 10 वर्षाणि सुखेन विश्वामित्रेण सह निवसति इति अर्थः। तस्यां वसन्त्यां वर्षाणि पञ्च च राघव विश्वामित्र आश्रमे सौम्ये सुखेन व्यतिचक्रमुः। अथ काले तत्र निवसति इति अर्थः। अथ काले गते तस्मिन् किञ्चित् कालानन्तरं विश्वामित्रः महामुनिः सव्रीडः इव हो किम् अभवत् मम तपः विघ्नः कथम् अभवत् इति अनन्तरं पश्चात्तापं करोति। संवृत्तः चिन्ता शोकपरायणः। यत्र कामः भवति तत्र अनन्तरं चिन्ता शोकः भवति किल। तदेव अस्याः कथायाः वैशिष्ट्यं। बहु एतत् अस्माकं लाभः अस्ति एतत्। संवृत्तः चिन्ता शोकपरायणः बुद्धिः मुनेः समुत्पन्ना सामर्षा रघुनन्दना। इदानीं बुद्धिः भवति सव्रीडया सामर्षा बुद्धिः भवति। कथम् एतत् अभवत् इति। सर्वं सुराणां कर्म एतत् इति चिन्तयति। एतत् सर्वं देवानामेव कार्यमेतत् इति चिन्तयति। सर्वं सुराणां कर्म एतत् तपो अपहरणं महत्। तेषां देवानां तपसः अपहरणं कथं ते कुर्वन्ति इति आश्चर्यं प्राप्नोति। अहोरात्र अपदेशेन अहः रात्रः सैकल् चक्रम् इति कारणात् निमित्तात् अपदेशेन इत्युक्ते निमित्तेन गताः संवत्सराः 10। कथं 10 संवत्सराः गताः इति अहं न जानामि इति आश्चर्यम्। अहोरात्र इति निमित्तेन कथं समयः एवं
10 वर्षाः 10 संवत्सराः कथं गताः इति आश्चर्यम्। काममोहाभिभूतस्य विघ्नः अयं विघ्नः कथं प्रत्युपस्थितः अत्र इत्युक्ते काममोह अभिभूतस्य इति अस्ति। तादृश विघ्नः अयं। सः निश्वसन् मुनिवरः इत्युक्ते पश्चात्तापं। सः निश्वसन् मुनिवरः पश्चात्तापेन, पश्यतु अत्र पदमपि आगच्छति, पश्चात्तापेन दुःखितः अतीव दुःखं प्राप्नोति। तपः कथं विघ्नं, तपसा विघ्नं कथं भवति इति आश्चर्यं। तत् जीवने अपि यदा वयम् इन्द्रियनिग्रहं कुर्मः तत्र एतादृश आकर्षणीय सर्वतः भवन्ति जीवने अपि। भीताम् अप्सरसं दृष्ट्वा, इदानीं यदा सः जानाति दुःखितः भवति, कथम् एतत् अभवत् इति आश्चर्यं प्राप्नोति, तदा मेनका भीता भवति। इत्युक्ते भीताम् अप्सरसं दृष्ट्वा वेपन्तीं प्राञ्जलिं स्थितां मेनकां मधुरैः वाक्यैः विसृज्य, कोपं न करोति, शापं न ददाति इति आश्चर्यं। मेनकाम् अप्सरसं वेपन्तीं, वेपमानां प्राञ्जलिं स्थितां मेनकां मधुरैः वाक्यैः एव विसृज्य कुशिकात्मजः उत्तरं पर्वतं राम विश्वामित्रो जगामः। नाम अत्रापि विघ्नम् अस्ति, अन्यत्र गच्छामि इति अर्थः। यत्र विघ्नः नास्ति तत्र गच्छामि इति उत्तरं पर्वतं गत्वा तत्र नैष्टिकीं बुद्धिम् इत्युक्ते निष्ठा संपूर्णा, निष्ठायुक्ता बुद्धिः, नैष्टिकी बुद्धिः केवलं तपः एव इति समाधानचित्तं यत्र भवति, इत्युक्ते सिद्धि, कार्यसिद्धिः यत्र भवति, तादृशबुद्धिं कृत्वा, नैष्टिकीं बुद्धिं कृत्वा जेतुकामः महायशाः। जेतुकामः इत्युक्ते जयं प्राप्तुम् इच्छति। किं जयं? तपः इत्युक्ते इन्द्रिय जयं वा अथवा वसिष्ठस्य अपि अधिकम् अहं तपश्शक्तिं प्राप्नोमि इति जयमपि तदपि प्राप्तुम् इच्छा अस्ति किल तस्य। अतः जेतुकामः इत्युक्ते उभयमपि भवितुम् अर्हति। पुनः पुनः अपराजयं प्राप्नोति विघ्नेन किल। महायशाः कौशिकी तीरमासाद्य तपस्तेपे दुरासदम्। कौशिकी तीरं प्राप्य, पुण्य नदी तीरं प्राप्य तपः तेपे दुरासदम् इत्युक्ते इदानीं कोऽपि अत्र विघ्नं कर्तुं बहु कष्टं, तादृशतपः पुनः तप्यति। तस्य वर्षसहस्राणि घोरं तपः उपासतः। सः उपासते, तस्य उपासतः वर्षसहस्राणि घोरं तपः उत्तरे पर्वते राम देवतानाम् अभूत् भयम्। यदा सम्यक् एषः तपः करोति अविघ्नं, तदा देवतानां भयम् अभूत्। अमन्त्रयन् समागम्य सर्वे सर्षिगणाः सुराः। सर्वे देवर्षिगणाः, सर्षिगणाः, देवाः तत्र समागम्य मेलनं कृत्वा महर्षिशब्दं लभतां साधु अयं कुशिकात्मजः। एषः इदानीं पूर्वं ऋषिः आसीत्, इदानीं महर्षिः एषः इति सर्टिफिकेट्, इदानीं डिग्री अग्रिम ग्राड्युयेट् अनन्तरं PhD यथा भवति तथा। महर्षिशब्दं लभतां साधु अयं कुशिकात्मजः देवतानां वच श्रुत्वा सर्वलोकपितामहः। देवतानां वच श्रुत्वा ब्रह्मा अब्रवीत् मधुरं वाक्यं विश्वामित्रं तपोधनं। महर्षे स्वागतं। पूर्वं किम् अभवत्? ऋषे स्वागतम् इति अभवत्। इदानीं महर्षे स्वागतं। वत्स तपसा उग्रेण तोषितः अहं तुष्टितः
महत्त्वं भवान् महत्त्वं प्राप्तवान्, ऋषिमुख्यत्वम् अपि प्राप्तवान्, अतः ददामि, महत्त्वं ददामि, ऋषिमुख्यत्वं ददामि तव कौशिक। ब्रह्मणस्तु वच श्रुत्वा विश्वामित्र तपोधनः, ब्रह्मवचः श्रुत्वा विश्वामित्रः तपोधनः प्राञ्जलिः प्रणतो भूत्वा प्रत्युवाच पितामहं। पितामहं किं वदति? ब्रह्मर्षि शब्दम् अतुलम्। अतुलम् इत्युक्ते अत्यन्तम् उत्तमोत्तमम्, असामान्यं, समानमेव नास्ति। ब्रह्मर्षि शब्दम् अतुलं स्वार्जितैः कर्मभिः शुभैः यदि मे भगवन् आह, यदि भवान् वदति चेत् ततः अहं विजितेन्द्रियः इति चिन्तयति। अहं मन्ये अहमिदानीं विजितेन्द्रियः, इन्द्रिय जयं प्राप्तवान् इति मन्ये इति वदति। यदि भवान् ब्रह्मर्षि शब्दम् अतुलं वदति तर्हि अहं चिन्तयामि ततो अहं विजितेन्द्रियः इति वदति। तमुवाच तथा ब्रह्मा, तदानीं किं वदति ब्रह्मा? न तावत् त्वं जितेन्द्रियः इति वदति। इदानीं भवान् जितेन्द्रियः नास्ति भोः इति वदति। न तावत् त्वम् इत्युक्ते सम्पूर्णतया विजितेन्द्रियः नास्ति भवान्। पश्यतु, इन्द्रियजयं कियत् कष्टम् इति पश्यन्तु। तस्य विश्वामित्रस्य एव एतादृश उग्रतपेन तपसा अपि अस्माकं सामान्यजनानां कथम् इति आश्चर्यम् अत्र। तदेव कथा अत्र अस्माकम् अपि जीवने सहायं करोति। ततो ब्रह्मा न तावत् त्वं जितेन्द्रियः यतः यतस्व, इदानीं पुनः प्रयत्नं करोतु इति वदति। यतस्व इत्युक्ते यत्नं करोतु। यतस्व मुनिशार्दूला इत्युक्त्वा त्रिदिवं गतः पुनः स्वर्गलोकं गच्छति। विप्रस्थानं यदा प्रस्थानं कुर्वन्ति देवाः, विप्रस्थितेषु देवेषु विश्वामित्रः महामुनिः पुनः तपः करोति। ऊर्ध्वबाहुः निरालम्बः वायुभक्षः तपः चरन्। पश्यन्तु, इन्द्रियजयं सामान्यं नास्ति इत्येव अत्र सारांशः। ऊर्ध्वबाहुः आलम्बनमेव न भवति, निरालम्बः केवलं वायुभक्षः कृत्वा तथा तपः चरति विश्वामित्रः। चरन् घर्मे क्षम्यताम्, घर्मे इत्युक्ते अतितापः भवति ग्रीष्मकालः। पञ्चतपा भूत्वा इत्युक्ते अग्नयः, पञ्चाग्नयः परितः भवन्ति। तस्मिन् मध्ये इत्युक्ते यदा उष्णम् अग्निनाम् इत्युक्ते अवन् मध्ये स्थित्वा तपः करोति इति अर्थः अस्ति। घर्मे पञ्चतपा भूत्वा वायुभक्षं कृत्वा सर्वं त्यक्त्वा इति। तत्रापि सः तपोबलात् तत्र उग्रतपः तथा भवति, तत्र जीवति इति अर्थः। तपोबलात् इतोपि अधिकं भवति तपोबलम् इति अर्थः। एवं भूत्वा वर्षासु अपि कुत्र आश्रयं प्राप्नोति इत्युक्ते आकाशसंश्रयः। वर्षं भवति, आश्रमे आच्छादनं कृत्वा अन्ते सम्यक् सुखेन तपः करोमि इति न। यत्र वर्षाः भवन्ति तत्र आकाशमेव संश्रयः इत्युक्ते कष्टम्, अतिकष्ट परिस्थितिषु अपि सः उग्रतपः पुनः करोति इति अर्थः। ऊर्ध्वबाहुर्निरालम्बः वायुभक्षः तपश्चरन् घर्मे पञ्चतपाः भूत्वा वर्षासु आकाशसंश्रयः। शिशिरे इत्युक्ते शीतकाले अत्यन्तं शीत, यत् सर्वत्र स्नो यत्र भवति
तदापि सलिलेशायी इत्युक्ते जले एव आश्रयं कृत्वा रात्रि अहनि तपोधनः इत्युक्ते ग्रीष्मकाले अग्नि यत्र भवति तस्मिन्नपि तपः करोति, वर्षासु अपि आकाशसंश्रयं कृत्वा तपः करोति, शीतकाले सलिलाश्रयं कृत्वा रात्रि अहनि तपोधनः, एवं वर्षसहस्रं हि तपः घोरम् उपागमत्। तस्मिन् संतप्यमाने तु विश्वामित्रे महामुनौ संतापः सुमहानासीत् सुराणां वासवस्य च। संतापः भयं वासवस्य इन्द्रस्य अपि सुराणामपि। रंभाम् अप्सरसं शक्रः सर्वैः सह मरुद्गणैः उवाच आत्महितं वाक्यम् अहितं कौशिकस्य च। रंभाम् अप्सरसं शक्रः वदति किम् उवाच आत्महितं वाक्यं यत् इन्द्रस्य हितं वाक्यं वदति, परन्तु तत् कौशिकस्य विश्वामित्रस्य अहितं वाक्यं। वाक्यम् अहितं कौशिकस्य च, हितं शक्रस्य च। इत्युक्ते उवाच आत्महितं वाक्यम् अहितं कौशिकस्य च। एतदेव रामायणस्य आश्चर्यम्। एकस्मिन्नेव वाक्ये वाल्मीकि तथा विरचयति तथा सः। एवमस्ति। रम्भां किं वदति इन्द्रः इत्युक्ते अग्रिम 64तमः सर्गः। सुरकार्यमिदं रम्भे देवकार्यम् इति वदति। रम्भे कर्तव्यं सुमहत् त्वया, सुमहत् देवकार्यं लोभनं कौशिकस्य इह काममोहसमन्वितं। लोभनं करोतु काममोहसमन्वितं करोतु इति वदति। तथा उक्ता सा अप्सरा राम सहस्राक्षेण धीमता। शक्रेण सहस्राक्षेण व्रीडिता प्राञ्जलिः वाक्यं प्रत्युवाच सुरेश्वरं। लज्जया प्राञ्जलिः वाक्यं वदति। किं वदति? अयं सुरपते। अयम् इत्युक्ते एषः विश्वामित्रः। हे सुरपते, हे इन्द्र, अयं विश्वामित्रः घोरः महामुनिः विश्वामित्रः क्रोधम् उत्स्रक्ष्यते। क्रोधं घोरम् उत्स्रक्ष्यते मयि देव न संशयः। ततः हि मे भयं देव प्रसादं कर्तुमर्हसि। एवमुक्तः तया राम समयं भीतया तदा। भीतया एवं कंडीशन, समयं नाम एतत् अत्र वर्तते इति वदति किल। सभयं, क्षम्यतां, सभयं वाक्यं वदति। सभयं वाक्यं भीतया तदा एवमुक्ता तया। तामुवाच सहस्राक्षः वेपमानां कृताञ्जलिं मा भैषी। भयं मा करोतु इति वदति। रम्भे भद्रं ते इति इन्द्रः वदति। कुरुष्व मम शासनं, मम शासनं करोतु इति वदति। कोकिलः हृदयग्राही माधवे रुचिरद्रुमे। कोकिलः ध्वनिः भूत्वा रुचिरद्रुमे, अतीव सुंदर प्रदेशे, द्रुमे इत्युक्ते वृक्षे, स्थले, अहं कन्दर्पसहितः स्थास्यामि तव पार्श्वतः। तव पार्श्वे एव अहं स्थास्यामि। कामसहितः, कन्दर्पसहितः। त्वं हि रूपं बहुगुणं कृत्वा परमभास्वरम्। रूपं बहु उत्तम रूपं कृत्वा परमभास्वरं,
यथा विद्युत् इव जलदे मेघे तं ऋषिं कौशिकं भद्रे भेदयस्व तपस्विनं तपो भंगम करोतु इति वदति। सा श्रुत्वा वचनं तस्य कृत्वा रूपम् अनुत्तमं लोभयति। ललिता अतीव सूक्ष्मतया लोभयामास ललिता विश्वामित्रं शुचिस्मिता। स्मयं शुचि उत्तम सौंदर्य स्मयं शुचिस्मिता कोकिलस्य तु शुश्राव वल्गु इत्युक्ते अतिसुन्दर मनोहर ध्वनिं करोति श्रावयति। व्याहरतः स्वनं स्वनम् इत्युक्ते ध्वनिः व्याहरत इत्युक्ते वदति कोकिलस्य स्वरं सम्प्रहृष्टेन मनसा तदा मनसः अपि आनन्दः भवति। सम्प्रहृष्टेन मनसा स च एनाम् अन्ववैक्षत। सः विश्वामित्रः अतीव आनन्देन मनसा एनाम् अन्ववैक्षत पश्यति। अथ तस्य च शब्देन गीतेन अप्रतिमेन च आहा शब्दः गीतः कियत् सुन्दरमस्ति इति दर्शनेन च रम्भायाः मुनिः किं करोति? दर्शनेन च रम्भायाः मुनिः सन्देहमागतः। इदानीं सन्देहम् आगच्छति तस्य। सहस्राक्षस्य तत् सर्वं विज्ञाय मुनिपुङ्गवः ओहो एतत् इन्द्रस्य सहस्राक्षस्य एतत् सर्वं विज्ञाय मुनिपुङ्गवः रम्भां क्रोधसमाविष्टः शपति शशाप कुशिकात्मजः। क्रोधसमाविष्टः शशाप कुशिकात्मजः किं वदति? यत् मां लोभयति यन्मां लोभयसे रम्भे कामक्रोधजयैषिणम् अहं कामक्रोधजयं प्राप्तुम् इष्टवान्। भवती मां लोभयति अतः दशवर्षसहस्राणि शैली स्थास्यसि दुर्भगे। दौर्भाग्यरूपिणी शैली स्थास्यसि 10 वर्षसहस्राणि इति शापं ददाति। ब्राह्मणः सुमहातेजाः तपोबलसमन्वितः उद्धरिष्यति रम्भे त्वां मत्क्रोधकलुषीकृताम्। अनन्तरं कश्चित् ब्राह्मणः यदा आगच्छति सुमहातेजा तपोबलसमन्वितः तदानीम् अस्मात् पापात् उद्धरिष्यति त्वाम् इति वदति। कथं शापविमोचनम् इत्यपि वदति। परन्तु बहु दीर्घकालं शैली भूत्वा तथा भवतु। एवमुक्त्वा महातेजा विश्वामित्रो महामुनिः अशक्नुवन् धारयितुं कोपं सन्तापम् आत्मनः। तत्रापि कोपं धारयितुं न शक्नोति अन्तरङ्गे। तेन अपि तस्य तपोभङ्गं भवति कोपेन अपि। तस्य शापेन महता रम्भा शैली तदा अभवत्। वच श्रुत्वा च कन्दर्पः महर्षेः स च निर्गतः। कामरूप कन्दर्पः अपि ततः निर्गच्छति दूरं गच्छति। कोपेन च महातेजा तपोपहरणे कृते। इदानीं कोपेन तपो अपहरणं भवति। तेन तपोपहरणे कृते इन्द्रियैः अजितैः इन्द्रियजयं न प्राप्नोति किल कोपेन। अतः राम न लेभे शान्तिमात्मनः। इदानीम् आत्मनः शान्तिं न प्राप्नोति। अग्रिम सप्ताहान्ते वयं पश्यामः। किञ्चिदेव अस्ति, समापयामः। एकं श्लोकत्रयमेव अस्ति, समापयामः। तस्य शापेन महता रम्भा शैली तदा भवत्। वच श्रुत्वा च कन्दर्प महर्षे स च निर्गतः। कोपेन च महातेजा तपोपहरण कृते इन्द्रियैः अजितैः राम न लेभे शान्तिमात्मनः। आत्मशान्तिः न भवति। बभूव अस्य मनश्चिन्ता। चिन्ता आगच्छति मनसि।
तपोपहरणे कृते तपस्य अपहरणम् अभवत् उपहरणं तपः तपोपहरणे हरणं भवति नैवं क्रोधं गमिष्यामि न च वक्ष्ये कथञ्चन इदानीं चिन्तयति अहं किमपि न वदामि क्रोधं न गमिष्यामि इति मनसि स्वयं वदति यदि क्रोधं प्राप्नोमि तर्हि मम तपः भग्नं भवति किल इति नैवं क्रोधं गमिष्यामि न किञ्चिदपि वदामि इतः परं न च वक्ष्ये कथञ्चन तूष्णीं तिष्ठामि इति चिन्तयति अथवा नोच्छ्वसिष्यामि उच्छ्वसनम् इत्युक्ते उच्छ्वासनिश्वासः किल तादृश अपि न करोमि इति वदति संवत्सरशतान्यपि अहं हि शोषयिष्यामि आत्मानं विजितेन्द्रियः प्राणमपि उच्छ्वासनिश्वासमपि न स्वीकरोमि तावत् यावत् हि मे प्राप्तं ब्राह्मण्यं तपसार्जितं यावत् ब्राह्मण्यं तपसार्जितं प्राप्तं तावत् अनुच्छ्वसन् इत्युक्ते प्राणमपि न स्वीकरोमि नासिकया अनुच्छ्वसन् अभुञ्जानः किमपि न खादामि अभुञ्जानः तिष्ठेयम् अनुच्छ्वसन् अभुञ्जानः तिष्ठेयं शाश्वती समाः अनेकानि वर्षाणि एवं करोमि न हि मे तप्यमानस्य क्षयं यास्यन्ति मूर्तयः मम शरीर अवयवाः मूर्तयाः यदा यदा तपः करोमि तदा क्षयं न प्राप्नुवन्ति किल शरीरावयवः शरीरं तु निवसति तपकालसमये अतः न हि मे तप्यमानस्य क्षयं यास्यन्ति मूर्तयः एवं वर्षसहस्रस्य दीक्षां स मुनिपुङ्गवः चकार अप्रतिमां लोके प्रतिज्ञां रघुनन्दन सामान्य प्रतिज्ञा नास्ति एतत् अप्रतिमा प्रतिज्ञा अस्ति वर्षसहस्रमपि एवं तपः करोमि इति दीक्षां स्वीकरोति शाश्वती समाः अनुच्छ्वसन् अभुञ्जानः इति एवं घोरं तपः करोति केवलम् इन्द्रियाणां जेतुं कामक्रोध जयं प्राप्तुम् एवं करोति विश्वामित्रः इति 64तमः सर्गः अग्रे वयम् अनुवर्तयिष्यामः अग्रिमसप्ताहान्ते मङ्गलश्लोकेन ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्तिः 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 हरि ओं नमो नमः धन्यवादः महोदय नमस्ते सेंट्रल टाइम शिकागो टाइम नमो नमः धन्यवादः महोदय